श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्यस्यां मालिकायाम् अद्यतनश्लोकः वर्तते अत्र। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अत्र पदच्छेदः एवं भवति। अज्ञानतिमिरान्धस्य, अज्ञानतिमिर अन्धस्य समस्तपदमेव अस्ति, मध्ये सन्धिः अस्ति, दीर्घसन्धिः। ज्ञानाञ्जनशलाकया, ज्ञान अंजनशलाकया चक्षुः उन्मीलितम्, उत्मीलितम् उन्मीलितं येन तस्मै श्रीगुरवे नमः। अन्वयं पश्याम। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया येन चक्षुः उन्मीलितं तस्मै श्रीगुरवे नमः। एतस्य अयं भावः अत्र अस्ति। पुनः गुरोः प्रार्थना अत्र अस्ति। वयं गुरुं नमामः। यः अज्ञानतमसा अन्धः अस्ति तादृशस्य जनस्य चक्षुः अथवा नेत्रम् उन्मीलयति सः गुरुः। कथम् उन्मीलयति? कया? ज्ञानम् इति अंजनशलाकया सः अज्ञानेन यः अन्धः अस्ति, किमपि द्रष्टुं न शक्नोति, तादृशः चक्षुषा अन्धः यः भवति सः बाह्यवस्तूनि द्रष्टुं न शक्नोति। किन्तु यः ज्ञानान्धः भवति सः सर्वमपि ज्ञातुं न शक्नोति। किन्तु गुरुः तस्य नेत्रोन्मीलनं कृत्वा तस्मै ज्ञानस्य प्रकाशं दर्शयति। तादृशाय गुरवे नमः, गुरवे प्रणामः इति एतस्य श्लोकस्य भावः वर्तते। अत्रापि अनुष्टुप्छन्दः एव वर्तते। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अस्तु, पुनः अन्यं श्लोकं स्वीकृत्य आगच्छामि। धन्यवादः।